हाँ। ओम नमस्ते गणपते। त्वमेव प्रत्यक्षं तत्त्वमसि। त्वमेव केवलं कर्तासि। त्वमेव केवलं धर्तासि। त्वमेव केवलं हर्तासि। त्वमेव सर्वं खलिदं ब्रह्मासि। त्वं साक्षात् वार्तासि नित्यम्। ऋतं वच्मि सत्यं वच्मि। अवत्वम् अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुशानमवशिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोर्ध्वातात् अवधरातात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मया त्वम् आनन्दमयस्त्वं ब्रह्ममयः। त्वं सच्चिदानन्दाद्वितीयोऽसि नित्यम्। त्वं सच्चिदानन्दद्वितीयोऽसि। त्वं प्रत्यक्षं ब्रह्मासि। त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं तत्त्वो जायते। सर्वं जगदिदं त्वयि तिष्ठति। सर्वं जगदिदं त्वयि लयमेष्यति। सर्वं जगदिदं त्वयि प्रत्यक्षि। त्वं भूमिरापो नलो नीलो नभः। त्वं चात्वरि वाक्पदानि। त्वं गुणत्रयातीतः। त्वं देहत्रयातीतः। त्वं कालत्रयातीतः। त्वं मूलाधारस्थितोऽसि नित्यं। त्वं शक्तित्रयात्मकः। त्वं योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरूपम्। गणादि पूर्वमुच्चार्य वर्णादि तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुस्थितं तारेण रुद्रम् एतत्तव मनस्वरूपं। गकार पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वार शान्तरूपं बिन्दुरुतरूपं नादसन्धानं संहिता संधिः शेषा गणेशविद्या गणकऋषिः नीचत गायत्री छन्दः। ओम गणपतिर्देवता। ओम गणपते नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमं कुशधारिणं हृदयं च वरदं हस्तिने बिभ्रामं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् अविर्भूतये च सृष्टादौ प्रकृतेः पुरुषात् परम् एवं ध्यायन्ति यो नित्यं स योगिनां वरः। नमो व्रातपते नमो गणपते नमः प्रमथपते नमस्ते तु लंबोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्ते नमो नमः। नमस्ते भैया। जय श्री कृष्ण जय श्री भैया। कृष्ण जी, बोलिए दीदी। ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि। त्वमेव केवलं कर्तासि। त्वमेव केवलं धर्तासि। त्वमेव केवलं हर्तासि। त्वमेव सर्वं खल्विदं ब्रह्मासि। त्वं साक्षादात्मासि नित्यम्। ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चातादव पुरस्तात् अवोत्तरातादव दक्षिणातादव चोर्ध्वातादव धरातात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः। त्वं सच्चिदानन्दो द्वितीयोऽसि। त्वं प्रत्यक्षं ब्रह्मासि। त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वै जगदिदं तत्त्वजायते। सर्वै जगदिदं तत्त्वतिष्ठति। सर्वै जगदिदं त्वयि लयमेष्यति। सर्वै जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः। त्वयि चत्वारि वाक्पदानि।
त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलधारास्थितोऽसि नित्यम् त्वं शक्तित्रयात्मकः त्वयि योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरम् गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वार परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपं गकार पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादः सन्धानं संहिता सिद्- सन्धिः शैषा गणेशविद्या गणकऋषिः गायत्री छन्दः गणपतिर्देवता ॐ गं गणपते नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्ते चतुर्हस्तं पाशमङ्कुशधारिणं रुद्रै च वरदं हस्ते बिभ्राणं मुसकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवै जगत्कारणमच्युतम् आविर्भूते च सृष्टुयादो प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनो वरः नमो व्रातपतये नमो गणपतये नमो प्रमथपतये नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्ते नमो नमः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वमाम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चातात् अवपुरस्तात् अव उत्तरातात् अवदक्षिणातात् अवचोर्ध्वातात् अवधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वतस्तिष्ठति सर्वं जगदिदं त्वयि लयमेषति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरोम् गणादिं पूर्वमुच्चार्यं वर्णादिं तदनन्तरम् अनुस्वार परतरः अर्धेन्दुलसितं तारेणुद्धम् एतत्तव मनुस्वरूपं गकारपूर्वरूपम् अकारो मध्यं रूपम् अनुस्वारस्थान्त्यरूपं बिन्दुरुत्तरूपं नादसन्धानं सहिता सन्धिः शैषा गणेशविद्या गणकऋषिः निच्रुद्गायत्री छन्दः गणपतिर्देवता ॐ गण गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्ते चतुर्हस्तं पाशाङ्कुशधारिणं रदचवरदं हस्ते बिभ्राणं मुषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितम्
भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृते पुरुषात् परम् एवं ध्यायन्ति यो नित्यं स योगी योगिनां वरः। नमो व्रात्पतये नमो गणपतये नमः प्रमथपतये नमस्तेस्तु लंबोदरा एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खलिन्द्वं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं मामवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चातात् अवपुरस्तात् अवरोत्तरातात् अवदक्षिणातात् अवचोर्ध्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममया त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्ष ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि त्वं सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं तत्त्वस्तिष्ठितं सर्वं जगदिदं त्वयि लयमेयशति सर्वै जगदिदं त्वयि प्रत्ययि त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरोम गणादिं पूर्वमूर्चार्य वर्णादिं तदनन्तरम् अनुस्वाराश्च परतरः अर्धेनुदिलसितं तारेण रुद्धम् एततौ मनुस्वरूपं गकारा पूर्वरूपम् अकारो मध्यम रूपम् अनुस्वारश्च चान्तरूपं बिन्दुरुत्तरूपं नादं सन्धानं सहिता संधिः शैषा गणेश विद्या गणकऋषिः निचित्र गायत्री छन्दः गणपतिर्देवता ओं गं गणपते नमः। एकदन्ताय विघ्नमहे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशं कुशधारिणं हृदयं च वरदं हस्ते बिभ्राणमुषध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारमुच्युतम् आविर्भूतं सृष्ट्याद्यौ प्रकृते पुरुषात् परम् एवै ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपते नमो गणपतये नमः प्रमथपतये नमस्तेस्तु लंबोदरायैकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमो नमः। जय श्री कृष्ण। ओम नमस्ते गणपते तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मसि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानम
शिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोर्ध्वातात् अवधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽस्ति त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वे जगदिदं त्वक्तो जायते सर्वे जगदिदं वक्तस्तिष्ठति सर्वे जगदिदं त्वयि लयमेष्यति सर्वे जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं त्रेयत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरोम वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरोम गणादिं पूर्वमुच्चार्य वर्णादि तदन्तरम् अनुस्वार परतरः अतेन्द्रुलसितं तोरणरुद्रम् एतत्त्वमनुस्वरूपं गकार पूर्वरूपम् अकारो मध्यरूपम् अनुस्वारश्चान्त्यरूपं उत्तररूपं नादसङ्गाणं संहितासन्धिः शेषा गणेश विद्यागणक ऋषिः निचृद्धा गायत्री छंदः गणपतिर्देवता ओम गण गणपते नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्ते चतुरहस्तं पाशमकुशधारिणं हृदय च वरदं हस्ते बिभ्राणं मूषध्वजं रक्तं लम्बोदरं कर्णकं रक्तवाससं रक्तगन्धानुलिप्तांग रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवै जगत्कारणमच्युतम् आविर्भूतं च सृष्टयादो प्रकृते पुरुषात् परम् एवं ध्यायन्ति यो नित्यं स योगी योगिना वरः नमो वातपतये नमो गणपतये नमः प्रथमपतये नमेस्तु लंबोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदये मूर्तये नमो नमः। ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वमाम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचां नमवशिष्यम् अवपश्चातात् अवपुरस्तात् अव उत्तरातात् अवदक्षिणातात् अवचोर्धात् अवधातारात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वज्जायते सर्वं जगदिदं तत्त्वतिष्ठति सर्वं जगदिदं त्वयि लयेमिष्यसि सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारोऽदित्योऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मस्त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ओम भूर्भुवस्वरोम ओम गणादिं पूर्व उच्चारं वर्णादि तदनन्तरम् अनुस्वार परतरम् अर्धेन्द्रमुलिसितं तारेण रुद्रम् एतस्त्वं मनुस्वरं स्वरूपं
अगकारं पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चन्द्ररूपं बिन्दोरोत्तमनादसन्धान संहितां संधिः शेषा गणेश विद्या गणक ऋषिः निश्चित गायत्री छन्दः गणपतिर्देवता ओम गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। एकदन्तश्चतुर्हस्तं पाशमं पूषधारिणं रुद्धं च वरदं हस्ते बिभ्राणु मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तानुगन्धिलं लुप्तांगं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवश् जगत्कारणम् अच्युतम् आविर्भूतं च सृष्टोऽद्य प्रकृते पुरुषात् परम् एवं ध्यायन्ति ये नित्यं सो योगिनः वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तु लंबोदराय एकदन्ताय विघ्ननाशिने शिवसूताय श्रीवरदमूर्तये नमो नमः। सिंधुताई डोलारे अनम्यूटची रिक्वेस्ट घेणार का? मयुरीताई पांडे हो. कॅमेरा ऑन करताय? म्हणून हे करून हे करून काय ते काय म्हणत आहे. ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं हर्तासि धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खलुदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वमम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानवं शिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोर्ध्वातात् अवधरातात् सरतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दादित्योऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमय विज्ञानमयसि सर्वे जगदेन तत्त्व जायते सर्वे जगदेन तत्त्व तिष्ठति सर्वे जगदेन त्वयि प्रत्यति नमेष्यति सर्वे जगदेन त्वयि प्रत्यति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं स्वं ब्रह्मा स्वं विष्णु स्वं रुद्र स्वं इन्द्र स्वं वायु स्वं चन्द्रस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरं गणादिपूर्वमुच्चारणि वर्णादि तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत् मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूप अनुस्वारस्य चान्त्यरूपं बिन्दुरुत्तरूपं नादसन्धानं सहिता गणेश विद्या गणक ऋषि नित्युक्ताय छन्दः गणपति देवता ओम गणपते नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तपाशमुकुशधरं रदं च वरदं हस्ते बिभ्राणं मूषकध्वजं रक्तं लम्बोदर शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्तां रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूत सृष्ट्याद् प्रकृते पुरुषात् परम् एवं ध्यायति नित्यस्य योगी योगिनावरः। नमो व्रातपते नमः गणपते नमः प्रमथपते नमस्तेस्तु लंबोदर एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। ओम नमस्ते गणपतये त्वमेव पक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वमिदं ब्रह्मासि तं साक्षादात्मसि नित्यं ऋतुं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानुचानमवशिष्यम्
अवपश्चातात अवपुरस्तात अवोत्तरातात अवदक्षिणातात अवचोर्ध्वातात अवधरातात सर्वतो मा पाहि पाहि समन्तात् त्वं वाङ्मयश्चिन्मय त्वमानन्दमय ब्रह्ममय तं सच्चिदानन्दद्वितीयोऽसि तं पृक्षं ब्रह्मासि तं ज्ञानमयो विज्ञानमयोऽसि सर्वजगदं तत्त्वजायते सर्वजगदं तत्त्वतिष्ठति सर्वजगदं सर्वै जगदिदं त्वयि लयमेष्यति सर्वै जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि तं गुणत्रयातीतः तं देहत्रयातीतः त्वं कालत्रयातीतः तं मूलाधारस्थितो असि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं तं ब्रह्मा तं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्त्रं ब्रह्म भूर्भुवः स्वरों गणादिं पुरमुच्चारं वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलीसीतं तानेन रुद्धम् एतत् मनुस्वरूपं गकार पूर्वरूपम् अकारो मध्यरूपम् अनुस्वार शान्तरूपं बिन्दुरुत्तरूपं नाद संधानं संहिता संधिः सैषे गणेश विद्या गणक ऋषि निज विद्यागांति चंद गणिपर्ति दे गणपतिर्देवता ओम गण गणपते नमः एकदन्ताय विद्महे वक्रतुंडाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुरहस्तं पाशमकुशधारिणं रदं च वरदं हस्तबिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं देवै जगत्कारुणम् उच्यतम् आविर्भूतं षष्ठाद्यौ प्लुते पुरुषात् परम् एवं ध्याति नित्यं सोय नित्य योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्ते नमस्ते अस्तु लंबोदराय एकदंताय विघ्ननाशिने शिवसुताय श्री वरदमूर्ते नमो नमः. सुचित्राताई सोळंके अनम्यूटची रिक्वेस्ट घेणार का? सुचित्राताई. हम्म. सुचित्राताई कॅमेरा ऑन करताय का? हो दादा. सुचित्राताई. हो हो दादा. ओम नमस्ते गणपते त्वं प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं भर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यम् ऋतं वच्मि सत्यं वच्मि अवतु माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अमानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दादितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तिष्ठति सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरो
गणादिं पूर्वमुच्चार वर्णादिं तदनन्तरम् अनुसार परतरः अर्धेन्दुलसीतं तारेण रुद्धम् एतद्वमनुस्वरूपं गकार पूर्वरूपम् आकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तरूपं नादसन्धानं संहिता सन्धिः शेषा गणेशविद्या गणकऋषिः निःसृत गायत्री छन्दः गणपतिर्देवता ॐ गणपते नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। एकदन्तेन चतुर्हस्तं पाशमङ्कुशधारिणं हृदयं च वरदं हस्तैर्बिभ्राणं मूषकध्वजां रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपूजितां भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्टादौ प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगो योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। घ्या ताई. हा ओम नमस्ते गणपते तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वं खल्विन्दं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुजानमवशिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोर्ध्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वयि चिन्मय त्वमानन्दमयस्त्वं ब्रह्मय त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वयि ज्ञानमयो विज्ञानमयोऽसि सर्वै जगदिदं तत्त्वो जायते सर्वै जगदिदं त्वत्ततिष्ठति सर्वै जगदिदं त्वयि लयमेषति सर्वै जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वयि चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वमूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वायोगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरो गणादीन् पूर्वमुच्चार्य वर्णादीन् तदनन्तरम् अनुस्वार परतः अर्धे दुलसितं तारेण रुद्धम् एकत्वमनुस्वरूपं गकार पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारचान्तरूपं बिन्दुरुत्तररूपं नादसन्धानं संहिता सन्धि सैषा गणेश विद्या गणकृषिः निःसृत गायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गं गणपते नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तै चतुर्हस्तं पाशमङ्कुशधारिणं हृदयं च वरदं हस्तैर्बिभ्राणमूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितम् भक्तानुकम्पिनं देवै जगत्कारणमच्युतम् आविर्भूतं च सृष्टादो प्रकृते पुरुषात् परम् एवं ध्यायन्ति यो नित्यं स योगी योगिनां वरः। नमो व्रातपते नमो गणपते नमः प्रमथपते नमस्ते सुलम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्ते नमो नमः।
एतदथर्वशीर्षयोधिते स ब्रह्म भूयाय कल्पते स सर्वविघ्नैः बाध्यते स सर्वतः सुखमेधते स महापापात्रमुच्यते सायमधीयाणो दिवस्कृतं पापन्नाशयति प्रातरधीयाणो रात्रिकृतं पापन्नाशयति सायं प्रातः प्रयुञ्जानो पापो पापो भवति धर्मार्थकाममोक्षं च विन्दति इदमथर्वशीर्षमशिष्टाय न देयं यो यदि मोहात् दास्यति स पापीयान् भवति सहस्रावर्तनाद्ययं काममधीते तन्नेन साधयेत् अनेन गणपतिमभिष्यन्ति स वाङ्गी भवति चतुर्थामणश्नं जपति स विद्यावान् भवति अथर्वणवाक्यं चरणं विद्या न भेति कथा ताई तुम्ही म्यूट झालात. तुमचा आवाज येत नाहीये ताई. एक मिनिट, परत एकदा. आता येतोय? येतोय ताई. कुठून म्हणू दे? यो दुर्भांकुरयजते. यो दुर्वाङ्कुरैर्यजति स वैश्रवणोपमो भवति यो लाजैर्यजति स यशवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वैञ्चित् फलमवाप्नोति यस्साजसमेद्धभिर्यजति सर्वं लभते स सर्वं लभते अष्टो ब्राह्मणान् सम्यग्राहीत्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महारथ्या प्रतिमा सन्निधो वा जप्त्वा सिद्धो मन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते महाप्रत्यवायात् प्रमुच्यते स सर्वविद् भवति य एवं वेद इत्युपनिषत् ॐ सहनावतु सहनौ भुनक्तु सवीर्यकर्वावहै तेजस्विनावधीतमस्तु मा विद्वेषावहै ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षवीर्यजत्राः स्थिरैरङ्गैः सुष्ठुवांसस्तनूभिः वेशेम देवहीत यदायुः ॐ स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदः स्वस्ति नस्तार्षयो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्ति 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 इति श्री गणपति अथर्वशीर्ष सम्पूर्णम्